नमस्कारः। अस्यां वैदिक अध्ययन कक्षायां भवतां समेषां हार्दं स्वागतम्। अहम् डॉक्टर सुधीर कुमारः। अहम् विशिष्ट संस्कृत अध्ययन केंद्रे जवाहरलाल नेहरू विश्वविद्यालये संस्कृत प्राध्यापको अस्मि। अहम् तत्र प्रमुख रूपेण वेदा अध्ययनं कारयिष्यामि। अद्य वयम् अथर्ववेदस्य ब्रह्मचर्ये सूक्तस्य विषये पठिष्यामः। अस्मिन् सूक्ते षड्विंशतिः मन्त्राः सन्ति। अस्य ऋषि ब्रह्मा वर्तते। अस्य सूक्तस्य देवता ब्रह्मचारी च अस्ति। अस्मिन् सूक्ते ब्रह्मचारिणः स्वरूपं निरूपितम् अस्ति। ब्रह्मचर्यस्य च महत्त्वं वर्णितम् अस्ति। सामान्यरूपेण ब्रह्मचर्यस्य तात्पर्यम् इन्द्रियनिग्रहेण वर्तते, परन्तु केवलम् एतद् ईषद्वृत्तम् अस्ति। ब्रह्मनाम वेदस्य परमात्मनः अपि वर्तते, अतः तस्मिन् परमात्मनि यः आचरति, यः परमात्मानं ध्याययति, वेदाध्ययनं च करोति, स ब्रह्मचारी इति नामना अभिधीयते। ब्रह्मचारी तपसा श्रमेण च पृथ्वीलोकस्य द्युलोकस्य च ज्ञानं गुरुः प्राप्नोति, तेन च माध्यमेन स ब्रह्मचारी लोकोपकारं करोति। अनेन सह एव सः उभयो लोकयोः ज्ञानं प्राप्नोति। एतदर्थं स ब्रह्मचारी गुरुकुले प्रवेष्टुकामस्य ब्रह्मचारिणः आचार्यः उपनयनं विधाय तं दिवसत्रयं यावन्निरीक्षयः तस्य रुच्यनुसारं कस्मिश्चित् वर्णे दीक्षां ददाति। तस्मिन्नेव अवसरे विद्वत्पुरुषः, धनिकः, नागरिकः, विद्वांसः, ये च अन्ये सामान्यजनाः सन्ति, ते अपि तं ब्रह्मचारिणं द्रष्टुं समागच्छन्ति। ब्रह्मचर्ये महिमा अतीव विस्तृतो वर्तते। ब्रह्मचारी राजा राज्यस्य संरक्षणे तत्परो भवति। ब्रह्मचारी आचार्य अपि राज्यरक्षायां स्वकर्तव्यनिर्वहनं करोति। आचार्यो अपि ब्रह्मचारिणम् इच्छति। ब्रह्मचर्येण एव विद्वांसः पुरुषः मृत्युं स्वस्मात् दूरीकरोति। ब्रह्मचर्ये पालनं कृत्वा युवान ब्रह्मचारी पतिरूपेण प्राप्नोति युवति। संसारे ये अपि वनस्पतयः सन्ति, याश्च ओषधयः सन्ति, ताः सर्वा अपि ब्रह्मचारिण्यः सन्ति। अस्य ब्रह्मचारी सूक्तस्य प्रथमे मन्त्रे ब्रह्मचारी इष्णश्चरति रोदसी उभे तस्मिन् देवाः सम्मनसो भवन्ति। स यदाधार पृथिवीं दिवञ्च स आचार्य तपसा पिपरति। सूक्तम् एतत् ब्रह्मचारी विषयकं वर्तते। तस्य सूक्तस्य अयम् आदिमन्त्रः। एतस्मिन् मन्त्रे ब्रह्मचारिणः कर्माणां वर्णनम् अस्ति। ब्रह्मनाम वेदस्य परमात्मनो वा तस्मिन् ये आचरति, ये विरचति, ये रमते, स ब्रह्मचारी इति उच्यते। ये उपस्थिन्द्रिये संयमं कुरुते, सोऽपि ब्रह्मचारी कथ्यते। यतो हि परमात्मनः प्राप्त्यर्थं अष्टाङ्गयोगस्य पालनम् आवश्यकं। तस्मिंश्च यमेषु ब्रह्मचर्यस्य अपि विधानं प्राप्यते। योगदर्शनानुसारं ब्रह्मचर्यस्य संसिद्धौ वीर्यलाभः भवति। वीर्यं नाम बलं, तच्च द्विविधं बलं विद्यायाः शरीरस्य च। उभयविधबलसंयुक्तो ब्रह्मचारी विद्यया पृथ्वीलोकस्य द्युलोकस्य पदपदार्थान् स्वानुकूलं कृत्वा नैसर्गिकनियमानुसारम् आचरणं करोति। ईदृशी ब्रह्मचारिणी तस्य सर्वाणि अपि इन्द्रियाणि मनसः सह सम्यक् तिष्ठन्ति, येन शारीरिकबलस्य अपि वृद्धिर्भवति। एवं प्रकारेण ब्रह्मचारी पृथ्वीलोकं द्युलोकं धारयति, स्वानुकूलं च करोति। अथ च द्वितीये मन्त्रे ब्रह्मचारिणं पितरो देवजनाः, पृथग् देवा अनुसंयन्ति देवाः, गन्धर्वः एवम् अन्वायन्
त्रयत्रिंशत् त्रिशता षट् सहस्रः सर्वांसय देवांस्तपसा पिपरति। पूर्वमंत्रे उक्तः यत् ब्रह्मचारी तपसा आचार्यं पिपरति, मंत्रे अस्मिन् उच्यते यत् ब्रह्मचारी सर्वान् देवान् पिपरति, अर्थात् ब्रह्मचारिणः कार्याणि आचरणं वा ईदृशं भवति येन सर्वे अपि जड चेतनादयोः देवाः तृप्ताः भवन्ति। तस्य एकमपि कार्यं सृष्टिनियमस्य, सामाजिकनियमस्य, सांस्कृतिकनियमस्य वा विरुद्धं न भवति। अतः विद्वांसो पितरौ सामान्यजनः पशुपक्षिणः पर्यावरणम् इत्यादयः तस्य सर्वे देवाः तस्य अनुकूलम् एव आचरणं कुर्वन्ति। तृतीये मन्त्रे आचार्य उपनयमानो ब्रह्मचारिणं कृणुते गर्भम् अन्तः तं रात्रि तिस्र उदरे विभरति तं जातं द्रष्टुम् अभिसंयन्ति देवाः। अस्मिन् मन्त्रे ब्रह्मचारिणः उपनयन संस्कारस्य वर्णनमस्ति। बालकस्य उपनयनं कुर्वाणः आचार्यः तं बालकं तिस्रः रात्रि स्वपरिसरे गुरुकुले स्थापयति, तस्मै च आचारस्य उपदेशं ददाति। तस्य ब्रह्मचारिणः आचारादिकस्य व्यवहार आदिकस्य च निरीक्षणमपि करोति। अनन्तरं तं निरीक्ष्य कस्मिंश्चित् वर्णे तं ददाति, तं दीक्षयति। एषः तस्य आचार्यकुले द्वितीयं जनं भवति येन सह द्विज उपाधिं प्राप्नोति। तदा विद्वांसो जनः तं बालकं द्रष्टुम् एकत्रिता भवन्ति। अग्रिमे मन्त्रे वर्णनमस्ति ब्रह्मचर्ये एति समिधा समिद्ध कार्षणं वसानो दीक्षितो दीर्घसमश्रुः स सद्य एति पूर्वस्मात् उत्तरं समुद्रं लोकान् सङ्गृभ्य मुहुर् आचरिकृत्। अस्मिन् मन्त्रे अपि ब्रह्मचारिणः स्वरूपस्य तस्मिन् च स्थितस्य परोपकारभावनायाः वर्णनं विद्यते। यथोक्तं पूर्वमेतत् यत् ब्रह्मचारिणः द्यावा पृथिव्यौ इति द्वे समिधौ स्तः, तयोः ज्ञानेन प्रदीप्तः अर्थात् परा अपरा विद्ययोः प्रदीप्तः ब्रह्मचारी कृष्णाजिनम् अर्थात् ब्रह्मणि विचरन् कस्यचिद् वर्णस्य दीक्षां प्राप्य लौकिकपदार्थान् लोकं च उन्नतिमार्गे प्रेरयति। अग्रिमे मन्त्रे ब्रह्मचारी जनयन ब्रह्मापो लोकं प्रजापतिं परमेष्ठिनं विराजं गर्भो भूत्वा अमृतस्य योना विन्द्रो स भूत्वा असुरान् ततरः। अस्य मन्त्रस्य एतद् तात्पर्यमस्ति यत् ब्रह्मचारी आचार्यगर्भे अर्थात् तस्य कुले प्राक् वेदज्ञानं प्राप्य श्रेष्ठकर्मणः राजकर्मणः लोककर्मणः परमात्मभक्तयाः प्रचारं कुर्वन् प्राक्रमी भूत्वा ये सामान्यजनान् पीडां प्रदाय भोगविलासे रताः सन्ति तान् नराधमान् एष ब्रह्मचारी विनशयति। अग्रिमे मन्त्रे इमा भूमि पृथिवीं ब्रह्मचारी भिक्षाम् आजभार प्रथमो दिवं च ते कृत्वा समिधौ उपासते तयोर अर्पिता भुवनानि विश्वा। पूर्वगत मंत्रविषये पृथग रूपेण उपस्थाप्यस्यते। अस्मिन् मन्त्रे यत् ब्रह्मचारी प्राकर्तात् आचार्यात् उभयो लोकयोः ज्ञानं प्राप्नोति, अनन्तरं प्राप्तज्ञानस्य स्वव्यवहारे प्रयोगं करोति। एवं उभयो लोकयोः ज्ञानेन प्रदीप्तः स ब्रह्मचारी तयोर्मध्ये व्याप्तानि अन्यानि भुवनानि अपि जानाति। अग्रिमे मन्त्रे अर्वाग् अन्य इतो अन्यः पृथिव्याः अग्नि समेतो नवसि अन्तरे मे तयोः शयन्ते रश्मयोधि दृढास्ताना तिष्ठति तपसा ब्रह्मचारी। अर्थात् अस्मिन् मन्त्रे अग्निविद्यायाः वर्णनं विद्यते। यत् द्वौ अग्नि वर्तेते तयोः एकः सूर्यभूता दिवि स्थितो अस्ति, पृथिव्यां सामान्यः अग्नि वर्तते। एतयोः उभयोः अग्नयोः महत्त्वं बहुविधं वर्तते। पार्थिवपदार्थानां संस्कारः अग्निं विना न भवितुम् अर्हति। एवमेव सूर्यो अपि पृथिव्यां
जीवनस्य आधारे वर्तते। शौर्यः ऊर्जायाः पार्थिव अग्नेश्च ज्ञानं ब्रह्मचारी परिश्रमेण प्राप्नोति। तस्मिन् पारंगतो भूत्वा स ब्रह्मचारी लोकोपकारेण संलग्नो भवति। अग्रिमे मंत्रे आचार्यो मृत्युर्वरुणः सोम औषधयः पयः जीमूता आसन सत्वान् तैरिदं स्वराभूतम्। पूर्वेषु मंत्रेषु ब्रह्मचारिणः महिमा तस्य कार्याणि च वर्णितानि। अस्मिन् मंत्रे आचार्यस्य महिमा वर्णयते। यत् आचार्य मृत्युः वर्तते ये ब्रह्मचारिणः शिष्यस्य दुर्भावान् मारयति। स एव वरुणः वर्तते यः शिष्यं वृणोति। वरुणो वृणोति इति सतः इति निरुक्तः। स सोमो अपि वर्तते यः शिष्ये सौम्यताम् उत्पादयति। स एव औषधिवत् तस्य ब्रह्मचर्यस्य रक्षां करोति। स एव पयोवद् पोषणं करोति। स्वस्य ब्रह्मचारिण्यः शिष्यस्य आचार्यस्य एतैः गुणैः शिष्यस्य ब्रह्मचर्यं पूर्णं भवति। अग्रिमे मंत्रे वर्णनमस्ति आचार्यो ब्रह्मचारी ब्रह्मचारी प्रजापतिः प्रजापतिर् विराजति विराड इंद्रो अभवत् वशी। मंत्रे अस्मिन् उच्यते यत् राज्यस्य संचालकः राजा विद्याप्रदाता आचार्यः उभौ अपि ब्रह्मचारिणौ भवेत्। ब्रह्मचारी राजा विशेष रूपेण प्राक्रमी भवति, स्वराजस्य रक्षणे च समर्थो भवति। अन्ये मांडलिकाः राजानः तस्य मान्यं कुर्वन्ति। अतः अस्मिन् मंत्रे निरूपितम् अस्ति यदा आचार्य ब्रह्मचारी भवति तदेव स राज्यस्य रक्षामपि करोति, यदा आचार्य ब्रह्मचारी भवति तदैव स प्रजापतिरपि भवति, यदा राजा संपूर्ण ब्रह्मचर्येण नियुक्तो भवति तदैव स सम्यक रूपेण प्रजापालने समर्थो भवति इति भावः। अग्रिमे मंत्रे ब्रह्मचर्येण तपसा राजा राष्ट्रं विरक्षति, आचार्यो ब्रह्मचर्येण ब्रह्मचारिणम् इच्छते। अस्य भावः अस्ति आचार्य अर्थात राजा ब्रह्मचर्य पालनेन इन्द्रिय निग्रहणेन परिश्रमपूर्वकं राज्य संचालनेन एव राष्ट्रस्य रक्षणे समर्थो भवति। ब्रह्मचर्ये पालकः आचार्यः ब्रह्मचारिणं शिष्यमेव इच्छति, यतो हि स जानाति यत् ब्रह्मचारी एव विद्या ग्रहणे समर्थः भवति। यदा पर्यन्तं आचार्य ब्रह्मचारी न भविष्यति तदा पर्यन्तं स स्वकीयान् शिष्यान् अपि ब्रह्मचारी शिक्षा दाने न समर्थो भविष्यति इति वेदशास्त्रे मन्यते। अग्रिमे मंत्रे ब्रह्मचर्येण कन्या युवानं विन्दते पतिं अनड्वान् ब्रह्मचर्येण अश्वोघासं जिघर्षति इति। अस्मिन् मंत्रे यथा आचार्य कुले ब्रह्मचारी ब्रह्मचर्यस्य पालनं करोति तथैव आचार्य कुले कन्या अपि ब्रह्मचर्य पूर्वकं विद्याम् अधीत्य युवा काले ब्रह्मचारिणं पतिं आप्नोति। अनड्वान् अर्थात् अश्वादयः ये अपि बलिनः पशवः ब्रह्मचर्ये पालनेन एव घास सदृशं गरिष्ठं भोजनस्य पाचने समर्थाः भवन्ति। अस्मिन् मंत्रे कन्यानां गुरुकुले निवासः तेषां पठनं पाठनं च आवश्यकम् अस्ति इति अस्मिन् विषये अपि विचारः प्रस्तुतः। तेषामपि विद्योपादाने समानाधिकारः इति चर्चा विहिता वर्तते। अग्रिमे मंत्रे ब्रह्मचर्येण तपसा देवाः मृत्युम् अपाघनत्, इंद्रो है ब्रह्मचर्येण देवेभ्य स्वराभरत्। अर्थात ब्रह्मचर्यस्य महिमना एव देवाः विद्वांसः उपाध्यायाः इंद्रिय संयमनेन ब्रह्मचर्य पालनेन समीपम् आयातं मृत्युमपि दूरीकुर्वन्ति। भारतीय इतिहासे ब्रह्मचर्यस्य महिमनः बहुशः आख्यानानि सन्ति। भीष्मस्य ब्रह्मचर्य प्रतिज्ञा इच्छा मृत्योश्च वरम् भारतीय इतिहासे सुप्रसिद्धमेव। परमात्मा अपि स्वव्यवस्थानुसारं देवेभ्य जड़पदार्थेषु बलं दधाति। अग्रिमे मंत्रे औषधयो भूत भव्यम् अहोरात्रे वनस्पतिः संवत्सरः सहतुर्भिस्ते जाता ब्रह्मचारिणः इति। अस्मिन् मंत्रे प्राकृतिकेषु पदार्थेषु विद्यमानस्य निदर्शनं ऋषिणा प्रस्तूयते। प्रकृतौ ये अपि पदार्थाः सन्ति यञ्च प्राकृतिकं कर्म भवति तत् सर्वं ब्रह्मचर्येण एव जायमानाः भवन्ति। औषधयः वनस्पतयः
ये के अपि प्रकृतौ पदार्थाः सन्ति ते सर्वे यथार्थौ उत्पद्यन्ते। अहोरात्र चक्रम ऋतुभिः सह संवत्सरस्य आवर्तनम यथा नियमम एव जायमानम अस्ति। तात्पर्यम् एतदस्ति यत् जीवने संयमस्य पालनम् अति आवश्यकं वर्तते। अग्रिमे मंत्रे पार्थिवाः दिवाः पशवः आरण्यः ग्राम्याश्च ये अपक्षा पक्षिणश्च ये ते जाता ब्रह्मचारिणः। अर्थात् पूर्वे मंत्रे जडपदार्थानां ब्रह्मचर्यत्वं प्रदर्शितम्। अस्मिन् मंत्रे जडपदार्थानां जंगमानां पशुपक्षिणां ब्रह्मचर्यस्य निदर्शनं प्रदत्तं वर्तते। पृथिव्यां ये अपि पशवः सन्ति, आकाशे विराजमानः उड्डीयमानः ये पक्षिणः सन्ति, ते सर्वे अपि ब्रह्मचारिणः सन्ति। यतो हि सर्वे अपि पक्षिणः सर्वे अपि पशवः एते सर्वे प्रायः ऋतुगामिनः सन्ति। यथोचित समये एव ते संतान उत्पत्ति कर्मार्थम अभिगमनं कुर्वन्ति। एवमेव मनुष्याणामपि व्यवहर्तम् इति भावः। अस्मिन् मंत्रे चर्चा विहिता वर्तते। मानवः अपि संयमः अवश्यः करणीयः वर्तते। यदा प्रकृतौ पशुपक्षिणः ये संयमस्य पालनं कुर्वन्ति, अतः मानवेषु अपि संयम पालनं अति आवश्यकं वर्तते इति भावः। अग्रिमे मंत्रे वर्णनमस्ति पृथक सर्वे प्रजापत्याः प्राणानाम् आत्मसु बिभ्रते तान सर्वान् ब्रह्म रक्षति ब्रह्मचारिण्य आभृतम्। अर्थात् मंत्रगत भाव स्पष्ट एव। निखिलम् इदं जगत् प्रजापालकात् परमात्मनः उत्पन्नं भवति। संसारे अपि ये जीवाः सन्ति ते सर्वे अपि स्वस्मिन् प्राणान् बलं धारयन्ति, येन च ते जीवन्ति। ब्रह्मचारी स्वज्ञानेन तान ब्रह्मचर्यस्य उपदेशं करोति, तेषां ज्ञानस्य बलस्य च रक्षा भवति। मंत्रे अस्मिन् भावे अस्ति ये ईश्वरे आस्थां स्थापयन्ति, ये ईश्वर विश्वासिनः जनाः सन्ति ते स्वकीय आत्मबलं दृढीकुर्वन्ति। यथा च वेदे उक्तम् अस्ति ये आत्मदा बलदा यस्य विश्व उपासते ऋषिशं यस्य देवाः यस्य छाया अमृतम् यस्य मृत्युः कस्मै देवा हविषा विधेम। ईश्वरस्य बलं सर्वाधिकं बलं भवति इति मंत्रस्य भावः। अग्रिमे मंत्रे देवानाम् एतत् परिशूतम् अनभ्यारूढं चरति रोचमानं तस्माज्जातं ब्राह्मणं ब्रह्मज्येष्ठं देवाश्च सर्वे अमृतेन साकम्। अस्य मंत्रस्य भावः अर्थात् ऋषिणा उच्यते यत् ये ब्रह्मचारिणः विद्वांसः भवन्ति तेषु उत्साहप्रदायकः प्रदायकस्य तेजसः संचारः संचरन् तिष्ठति। अर्थात् ये उत्साहिनः भवन्ति तस्मांच तेजसः उत्साहात् एव तेषु ब्रह्मविषयकस्य ज्ञानस्य उत्पत्तिर्भवति। तेन सर्वे अपि विद्वांसः ब्रह्मचारिणः मनुष्याः अमृतेन अर्थात् ब्रह्मणाः सह तिष्ठन्ति। तात्पर्यम् एतत् यत् इदृशां विदुषां सांसारिक पदार्थेषु रुचिर्न भवति, तेषां प्रयत्नः ब्रह्मणः प्राप्तौ एव भवति। अग्रिमे मंत्रे वर्णनमस्ति ब्रह्मचारी ब्रह्मभ्राजत् बिभ्रति तस्मिन् देवा अधिविश्वे समोताः प्राणापानौ जनयन्नाद् व्यानं वाचं मनोहृदयं ब्रह्ममेधां चक्षुः श्रोत्रं यशो अस्मासु देहिन्न रेतो लोहितम उदरम। अस्य मंत्रस्य भावः अस्ति अर्थात् अस्मिन् मंत्रे ब्रह्मचारिणः गुणानां वर्णनं विहितम्, अपि च तस्मात् प्रार्थना अपि विहिता वर्तते। मंत्रे उक्तं यत् ब्रह्मचारी प्रकाशशीलं ईश्वरं स्वस्मिन् धारयति, एतद् स्पष्टमेव यत् ब्रह्म अर्थात् ईश्वरः भवति तस्मिन् यः विचरति स ब्रह्मचारी इति नाम्ना कथ्यते। आत्मनि परमात्मनः धारणेन सर्वे अपि उत्तमगुणाः ब्रह्मचारिणी आयान्ति, अतो हि तस्य मनसि ईश्वरस्य वासः भवति। तादृशः उत्तमगुणयुक्तः ब्रह्मचारी प्राणविद्यां व्याख्यानविद्याम् आत्मज्ञानं ब्रह्मविषयिकां बुद्धिं लोके उत्पादयति, येन लोकस्य अभ्युदयः निःश्रेयश्च सिद्धौ स्यायताम्। अन्ते च ब्रह्मचारिणः प्रार्थना क्रियते यथा ब्रह्मचर्येण
ब्रह्मचारिणः अंगानि दृढ़ानि भवन्ति तथैव अस्माकं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि च दृढ़ानि सन्तु इति। अंतिमे मंत्रे तानि कल्पत ब्रह्मचारी सलिलस्य पृष्ठे तपो अतिष्ठत् तप्यमानः समुद्रे सहस्नातो बभ्रू पिंगलः पृथिव्यां बहु रोचते। अस्मिन् मंत्रे ब्रह्मचारी ब्रह्मचर्ये काले तपः कुर्वन् गुरोः ज्ञानं प्राप्नोति। ब्रह्मचर्ये कालस्य उपमा अस्मिन् मंत्रे समुद्रेण प्रदत्तः अस्ति। अर्थात् यथा समुद्रः गंभीरः बृहञ्च भवति तथैव ब्रह्मचर्ये काले ब्रह्मचारी ज्ञानम् अवाप्य शनै शनै स्वस्मिन् गंभीरताम् आप्नोति। समुद्रः अर्थात् जलकणानां समूह एव वर्तते। एवमेव ज्ञानेन प्रदीप्त ब्रह्मचारी लोकस्य पोषकः सन् पृथिव्यां बहु रोचमानः तिष्ठति। अस्मिन् सूक्ते अस्माभिः पठितं यथा राजा तथा प्रजा एकस्मिन् राज्ये राजानं किं किं करणीयम् अस्ति, गौ नाम किम् अस्ति, ब्राह्मण नाम किम् अस्ति, ब्रह्म नाम किम् अस्ति, कथम् अस्य राज्यस्य भोगः करणीयः अस्ति, कथं सर्वेषां जनानां सेवाकार्यं कथा भवति, राजा प्रजां प्रति किं कुर्यात्, राजा कथं प्रजां सेवते इति अनेक विषयाः अत्र प्रतिपादिताः सन्ति। यदा राजा वेदादि विषयकं पठित्वा विद्वान् भूत्वा ब्राह्मणानां विदुषां ज्ञानीनां मुनीनां ऋषीणां सम्मानं करोति तदेव अस्मिन् राज्ये सस्यश्यामला धरा भविष्यति, वृष्टिः अपि भविष्यति, सस्य आदिकस्य सम्पन्नता भविष्यति। यदा जनाः सम्पन्नाः भविष्यन्ति तदा राष्ट्रमिदं सम्पन्नं अवश्यमेव भविष्यति इति अस्य सूक्तस्य भावः। इदानीम् उपसंहारः अस्ति। एवं प्रकारेण वयं पश्यामः परमात्मा च उभौ अपि ब्रह्मपदवाच्यौ ब्रह्मचारी इति वर्तते। जीवने ब्रह्मचर्यस्य का आवश्यकता वर्तते, जीवने ब्रह्मचर्यस्य किं महत्त्वम् अस्ति, ब्रह्मचर्येण राष्ट्रे कैलाभः भवति, ब्रह्मचर्यम् आधारीकृत्य मानवः अस्मिन् संसारे अस्मिन् राष्ट्रे अस्मिन् देशे अस्मिन् समाजे किं किं कर्तुं समर्थो भवति इत्यादि अत्र मया सम्पादितम्। अतः आधुनिके जीवने ब्रह्मचर्यः कथम् आवश्यकम् अस्ति एतदपि अस्माभिः विचारणीयम् अस्ति। ब्रह्मचर्यस्य महिमा अतीव गंभीरा वर्तते। यतोहि अस्मिन् वैदिक ब्रह्मचर्ये सूक्ते ब्रह्मचारिणः का स्थितिः वर्तते, आचार्यः कीदृशः भवेत्, ब्रह्मचारी कीदृशः भवेत्, राजा कीदृशः भवेत्, एता अत्र प्रस्तुताः वर्तते इति। ओम, धन्यवादः।